ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे भवामः। अच्सन्धिप्रकरणस्य एकचत्वारिंशः पाठः गतपाठः प्रवृत्तः। एकचत्वारिंशे अस्मिन् पाठे तत्र अस्माभिः उपसर्गाद्वृद्धातौ इति सूत्रमादाय विचारः कृतः। उपसर्गाद्वृद्धातौ इति सूत्रस्थः विचारः समापितः। तेनैव अन्तादिवच्च इति सूत्रस्थः विचारः अपि समाप्तिं गतः। एवञ्च तत्र खरवसानयोर्विसर्जनीयः इति सूत्रमपि तत्र प्राप्तिव्याजेन पठितं। नाम तस्य प्राप्तिः जायमाना आसीत् पूर्वान्तवद्भावेन प्रार्थ्यति उपार्थ्यति इत्यादिषु। अतः खरवसानयोः इति सूत्रस्य प्राप्तिः अत्र जाता तथापि न भवति। कुतः? यतः तत्र अस्माभिः पठितं यत् तत्र उभयथृक्षु कर्तरिचर्षिदेवतयोः इत्यादि निर्देशात् तत्र पूर्वान्तवद्भावे सति यः लब्धः भवति पदान्ते रेफः तस्य स्थाने विसर्गः न भवति इति। अतः उपार्थ्यति प्रार्थ्यति इत्यादौ अपि तत्र रेफस्य विसर्गत्वं न भवति इति। ततः परं धातौ इति पदग्रहणस्य चारितार्थ्यम् अस्ति वा न वा इत्यपि अस्माभिः विचारितम्। तत्र उपसर्गेण एव धातोः आक्षेपे सिद्धे धातौ इति योगविभागः पुनः वृद्धिविधानार्थं क्रियते इति अपि अस्माभिः पठितं। तेन किं प्रयोजनं? तेन प्रयोजनमिदं यत् पाक्षिकः प्रकृतिभावः अपि न प्रवर्तते। स च पाक्षिकः अर्थात् विकल्पेन प्रकृतिभावः ऋच्चिकः इत्यनेन सूत्रेण विधीयते। सः प्रकृतिभावः नापेक्षितः। ब्रह्मा ऋषि इतिवत् प्रारुच्छति इति तत्र सन्ध्यभावः नापेक्षितः इति कृत्वा एव तत्र अस्माभिः पुनः वृद्धिविधानं योगविभागसामर्थ्यात् कृतं। योगविभागश्च तत्र सूत्रस्य नाम योगविभागः च धातौ इति पदग्रहणेन साधयितुं शक्यः इति कृत्वा धातौ इति पदग्रहणम् अतिरिक्तं सूत्रे कृतं सूत्रकारेण इति एतावान् विषयः अस्माभिः सिद्धान्तप्रतिपादनपूर्वकं ज्ञातः। तत्र इदानीं वृद्धिप्रकरणे वयं वृद्धिविधानं पठन्तः स्मः। नानास्थितिषु नानानिमित्तेषु च वृद्धिविधानम् अस्माभिः वृद्धिरेचि इत्यतः आरभ्य एतेदत्योट्सु पुनः वार्तिकानि पुनः इदमेव सद्यः पठितं यत् उपसर्गाद्वृधातौ इति पठ्यमानं वर्तते। तदिदं वृद्धिविधानं षष्ठाध्यायस्य प्रथमे पादे भवति इत्यपि वयं जानीमः। अतः इदानीं तत्र अग्रे वृद्धिविधानस्य अस्मिन् प्रपञ्चे सूत्रम् इतोपि एकम् अत्र पठ्यमानं वर्तते। सूत्रं वर्तते वासुप्यापिशरेः इति
उपसर्गात् धृतधातौ इति सूत्रात् अनन्तरं साक्षात् विद्यमानं सूत्रं भवति। एतावता च अस्माकं एकचत्वारिंशः पाठः अपि समाप्तिं गतः। 42 पाठः इतः आरब्धः भवति। तत्र वा सुप्यापिशलेः इति सूत्रस्य पदच्छेदं पश्यामः यदि, तर्हि सूत्रे प्रथमं पदं वर्तते वा, द्वितीयं पदं वर्तते सुपि। सुप् इत्यस्य शब्दस्य सप्तमी विभक्तेः एकवचने सुपि इति रूपं भवति। ततः तृतीयं पदं भवति अपिशलेः इति। अपिशलि इति कश्चन व्याकरणस्य निर्माता अथवा व्याकरणस्य प्रवर्तकः ऋषिः, तस्य अपिशलि इति शब्दस्य षष्ठी विभक्तेः एकवचने अपिशलेः इति भवति, हरिवत् रूपाणि। तत्र व्याख्याता सूत्रार्थः कथं सम्पद्यते इति कथयन् वर्तते। किं कथयति पश्यन्तु। वासुपि उपसर्गादृतिधातौ इति पूर्वसूत्रम् अनुवर्तते। तत्र समग्रमेव सूत्रम् अनुवर्तते इत्यर्थः। आद्गुणः इत्यतः वृद्धिरेचि इत्यतश्च आदिति वृद्धिरिति च अनुवर्तते, एवं खलु। आदित्यस्यापि अनुवृत्तिः वर्तते, वृद्धिः इति पदस्यापि अनुवर्तनं वर्तते। अग्रे कथयति आदित्यनेन उपसर्गात् इति विशेष्यते इति तदन्तविधिः। आत् इत्यनेन सह उपसर्गात् इत्यस्य तत्र विशेष्यविशेषणभावो भवति, अतः तदन्तविधिः। केन? येन विधिस्तदन्तस्य विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति, एवं खलु। अग्रे उच्यते प्रत्ययग्रहणपरिभाषया सुप्शब्देन सुबन्तप्रकृतिकः धातुर्विवक्षितः इति। एवं किल। प्रत्ययग्रहणपरिभाषया का परिभाषा? प्रत्ययग्रहणे यस्मात् सः विहितः तदादेस्तदन्तस्य ग्रहणम्। तेन सुपिति प्रत्ययः खलु। प्रत्ययसमुदायविशेषस्य तत्र एतेन प्रत्याहारद्वारा प्रत्याहाराख्या काचित् संज्ञा सुप् इति। नाम प्रत्याहाराख्या इति न वक्तव्यं, परन्तु सुप् इति यः प्रत्याहारः सः सुप् इति कस्यचित् प्रत्याहारस्य नाम, स च प्रत्ययसमुदायः इति कृत्वा प्रत्ययग्रहणे तदन्ताः ग्राह्याः इत्युच्यते। अतः कीदृशः धातुः विवक्षितः इति चेत् सुबन्तप्रकृतिकः धातुः विवक्षितः। नाम तादृशः धातुः भवेत् यः धातुः सुबन्तः स्यात्। इदानीम् अत्र भवतां मनसि ये प्रथमतया एतत् शृण्वन्तः सन्ति, जिज्ञासा जायेत, किं भोः धातुः अपि सुबन्तत्वं भजते वा? धातुः अपि सुबन्तः भवति वा? सुप् अन्ते यस्य सः सुबन्तः। एवं रीत्या धातुरपि भवति वा? धातोः तिङन्तत्वं तु श्रुतं, नाम तिङ् तस्य अन्ते भवति, भवति, भवतः, भवन्ति इत्यादीनि रूपाणि। इदं सुबन्तत्वं कथम् इति जिज्ञासा स्यात्। सा जिज्ञासा अचिरेणैव स्पष्टा भविष्यति। सद्यः पङ्क्तेः सामान्यमर्थं पश्यन्तु। नाम प्रत्ययग्रहणपरिभाषया सुप्शब्देन सुबन्तप्रकृतिकः धातुः विवक्षितः। नाम तादृशः धातुः विवक्षितः यः धातुः सुबन्तः भवति। कथं भवति इति अग्रे ज्ञास्यते। अग्रे कथयति एकः पूर्वपरयोः इति चाधिकृतं। नाम एकः पूर्वपरयोः इति अधिकारः अत्र वर्तते इति। तदाह अवर्णान्ताद् उपसर्गात्
सुब्धाताविधि इति यद् उपरि उक्तं वासुप्याविशलेः इत्यत्र खलु उच्यते। किमुच्यते? अवर्णान्तात् उपसर्गात्, नाम तादृशः उपसर्गः यः अकारान्तः वर्तते, तस्मात् तादृशात् उपसर्गात् ऋकारादौ सुब्धातौ परे, नाम तादृशात् उपसर्गात् परतः यः उपसर्गः अकारान्तः स्यात् ततः परः कश्चन सुब् धातुः अपेक्षितः, नाम सुबन्तः धातुः अपेक्षितः। स च कीदृशः? ऋकारादिः, ऋवर्णः आदौ यस्य सः ऋकारादिः, तादृश ऋकारादौ सुब्धातौ परतः वृद्धिरेकादेशो वा स्यात्, नाम पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति इति। एवं खलु व्याख्याता कथयति सुबन्तप्रकृतिकधातौ परतः इत्यर्थः, नाम यस्य धातोः प्रकृतिः सुबन्ता भवति तादृशः धातुः यदा परतः भवति तदा कथयति सुबन्तस्य धातोरसम्भवात् इति। नाम सुबन्तस्य नाम सुबन्तधर्मः धातोः न भवितुमर्हति, एवं खलु। परन्तु सुबन्तप्रकृतिकः धातुः भवितुमर्हति, एवं किल। धातुः सुबन्तः भवितुं नार्हति, सुबन्तप्रकृतिकः धातुः भवितुमर्हति इति भेदः उदाहरणे स्फुटः भविष्यति। अग्रे कथयति एकादेश इति, नाम पूर्वपरयोः अचोरिति शेषः, नाम पूर्वपरयोः, तत्र एकः पूर्वपरयोः इति खलु अधिक्रियते, तस्य अधिकारो अत्र समायातः अधिकारोऽत्र समायातः भवति। अतः पूर्वपरयोः अचोः, नाम पूर्वपरयोः अचोः स्थाने इति शेषः, अर्थात् इति शेषः अत्र लब्धः भवति। यतः परतः यः ऋवर्णः वर्तते सः अपि अच् एव, ऋ अचि आयाति। पूर्वं किमुक्तम्? अवर्णान्तः उपसर्गः अपेक्षितः, सर्वथा तत्रापि सर्वथा अजेव लप्स्यते। अतः पूर्वपरयोः नाम पूर्वत्वेन परत्वेन अच् एव लभ्यते, अच् द्वयं लभ्यते इति कृत्वा अचोः इत्युक्तम्, एवं खलु। अग्रे कथयति यद्यपि ऋच्छ गतौ इत्यादिनां क्विपि धातुत्वं सुबन्तत्वं च सम्भवति। ऋच्छगतौ इति धातुः वर्तते, तस्मात् तत् कृतसंज्ञकः क्विप् प्रत्ययः यदि क्रियते तर्हि तस्य धातुत्वं सुबन्तत्वं च सम्भवति। यथा अहं वदामि, उदाहरणाय सरलम् उदाहरणं ददामि इतोपि एकम्। भूसत्तायाम् इति अस्ति किञ्चन धातुः, एवं किल। तस्मात् धातोः तिप् प्रत्ययः भवति, मध्ये विकरणप्रत्ययः आयाति, शपि इत्यादिः भवति, भवतः भवन्ति इत्यादीनि रूपाणि जायन्ते। समीचीनम्। परन्तु तत्र भूधातोः क्विप् प्रत्ययः यदि क्रियते, कृतसंज्ञकः क्विप् प्रत्ययः, तदा स एव धातुः प्रातिपदिकत्वं भजते, तस्माच्च सुप् प्रत्ययः आयाति। ततः भूः भुवौ भुवः एवं रीत्या अस्माभिः रूपाणि उच्यन्ते। तर्हि अभिप्रायः एषः, कृतप्रत्ययानां योजनेन धातवः अपि प्रातिपदिकत्वेन विपरिणमिताः भवन्ति, अथवा प्रातिपदिकत्वेन तेषां व्यवहारः जायते। प्रातिपदिकत्वेन यदि व्यवहारः जातः तर्हि ततः सुबुत्पत्तिः भवितुम् अर्हति। अतः ते ये धातवः आसन् पूर्वं कृतप्रत्ययोत्पत्तेः परं, नाम कृतप्रत्ययस्य उत्पत्तेः परं
तेषां सुबन्तत्वमपि सम्भवति। तादृशम् एव सुबन्तप्रकृतिकं धातुम् अत्र एतत् सूत्रम् इच्छति परतः। परन्तु कीदृशं तत्सर्वम् अग्रे तत्सूत्रार्थे अपि उक्तमेव। पश्यन्तु सूत्रे अवधानेन। ऋकारादौ सुब्धातौ नाम सुब्धातौ परतः, परन्तु कीदृशे सुब्धातौ परतः? ऋकारादौ नाम यस्य आदौ ऋकारः भवति। एवं किल। अयम् एतादृशः धातुः नामधातुः इत्यपि उच्यते, भवद्भिः श्रुतं स्यात्। अस्तु, पुनः पङ्क्तिमनुसरामः। यद्यपि ऋच्छगतौ इत्यादीनां क्विपि, एवं किल। ऋच्छगतौ इत्यतः तदेव कर्तरि क्विप् क्रियते यदि ऋच्छगतौ इति धातोः, तर्हि धातुत्वं सुबन्तत्वं च सम्भवति। नाम धातुत्वमपि सम्भवति, सुबन्तत्वमपि सम्भवति इति। तथापि यतः क्विप् प्रत्ययः आयाति स च कृत् प्रत्ययः वर्तते, सर्वलोपी च, तस्य सर्वस्यापि लोपो भवति। वकारस्य वेरप्रक्तस्य इत्यनेन अन्येषां च विद्यमानानां ततः पूर्वमेव, नाम वलोपात् पूर्वमेव इतसंज्ञत्वात् लोपः भवति। एवं खलु। कथयति तथापि तुल्यास्य सूत्रभाष्ये उपर्कारीयति इत्यादेः एतद् उदाहरणत्वेन भाष्ये उक्तत्वात् सुबन्तप्रकृतिके इत्येव व्याख्यानम् उचितम् इति। नाम तत्र क्विप् प्रत्यये सत्यपि ऋच्छ इत्यस्य धातोः धातुत्वं सुबन्तत्वं च प्राप्तं भवति। तथापि तत्र भाष्यप्रामाण्यात्, भाष्यं किं? तुल्यास्य प्रयत्नं सवर्णम् उपर्कारीयति इत्यादेः एतदुदाहरणत्वेन, नाम यथा उपर्कारीयति इति उदाहरणं तद्वत् प्रार्षभीयति, प्रर्षभीयति इत्यादीनि उदाहरणानि, एतादृशानि एव अत्र उदाहरणानि स्वीकर्तव्यानि। उक्तम् अग्रे एतदुदाहरणत्वेन भाष्ये उक्तत्वात्, नाम क्विबन्तानि अत्र उदाहरणानि न स्वीकर्तव्यानि, अत्र तु क्यजन्तानि उदाहरणानि स्वीकर्तव्यानि। इतोपि अत्र कञ्चन विशेषं वक्तुम् इच्छामि। नामधातवः अथवा सुब्धातवः केवलेन क्विप् प्रत्ययेन एव कृतसंज्ञकेन निर्मिताः भवन्ति इति नास्ति। ते तु धातवः तत्र अस्माकं क्यजादिप्रत्ययैः अपि निर्मिताः भवन्ति। अत्र इतोपि गतपङ्क्तौ इतोपि अवगन्तव्यः विषयः अवधानेन वर्तते। क्विप् इति प्रत्ययः द्विविधः वर्तते। एकस्तु सनादौ, सनादयः केचन वर्तन्ते, सनाद्यन्ता धातवः यैः तदेव तत्र नामधातवः सम्पन्नाः भवन्ति। नामधातूनां भवतां सामान्येन कश्चन सरलः परिचयः वर्तते यदि, तर्हि अत्र अवगमनं विशेषेण भवति। एकः वर्तते कृत् प्रत्ययः। कृत् प्रत्ययः धातोः विधीयते, एवं खलु। अतः धातोः प्रातिपदिकं सिद्ध्यति। नामधातुषु किं भवति? नामपदानि यानि वर्तन्ते, अथवा तत्र नाम सुबन्तानि यानि वर्तन्ते तेषां सुबन्तानां धातुत्वं निर्मीयते नामधातुषु इति भेदः वर्तते। एवं किल। नाम धातोः प्रातिपदिकत्वं सम्भवति यदि ततः कृतप्रत्ययः भवति, समीचीनं। सुबन्तानामपि धातुत्वं सम्भवति यदि सुबन्तेभ्यः सनादयः प्रत्ययाः विहिताः भवन्ति इति। सनादयश्च सनादयः नाम तत्र केचन प्रत्ययाः अष्टाध्याय्यां पठिताः वर्तन्ते। सन् क्यच्
क्यङ् काम्यच् इत्यादयः ते प्रातिपदिकानामपि धातुत्वं निर्मान्ति। एवमेव गतपङ्क्तौ किमुक्तं पश्यन्तु, यद्यपि ऋच्छ गतौ इत्यादीनां क्विपि धातुत्वं सुबन्तत्वं च सम्भवति। नाम ऋच्छगतौ इति धातोः क्विप् यदि कृतः तर्हि अस्य एव सुबन्तत्वं भवति। कुतः? कः क्विप्? कृतसंज्ञकः क्विप् इति समर्थव्यम् खलु। धातोः एव कृतसंज्ञकाः भवन्ति इति। कृदन्तानां च कृत्तद्धिसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा भवति इति। पुनः प्रातिपदिकत्वं यदि ऋच्छ इत्यस्य लभ्यते तर्हि ऋच्छ इत्यस्य एव पुनः धातुत्वमपि निर्मातुं शक्यते। कुतः? सनादिषु पठितः यः क्विप्, सनादिषु अपि एकः क्विप् पठितः वर्तते। सः क्विप् भिन्नः। सः क्विप् सुबन्तात् क्रियते, तदा तत् सुबन्तं धातुत्वेन विपरिणमितं भवति। एवं रीत्या अत्र सङ्गतिः कर्तव्या पङ्क्तेः। वस्तुतः अत्र यः विषयः मुख्यतया अवगन्तव्यः तत् इतः कथ्यते। तथापि तुल्यास्य सूत्रे, नाम तुल्यास्य प्रयत्नं सवर्णमिति सूत्रे उपार्कारयति इत्यादेः एतद् उदाहरणत्वेन भाष्ये उक्तत्वात्, नाम उपारकारयति एतादृशानि एव उदाहरणानि एतद् उदाहरणत्वेन स्वीकर्तव्यानि। एतदुदाहरणत्वेन नाम एतस्य सूत्रस्य उदाहरणत्वेन स्वीकर्तव्यानि। कथयति भाष्ये उक्तत्वात् सुबन्तप्रकृतिके इत्येव व्याख्यानम् उचितं। नाम सुबन्तप्रकृतिके धातौ परतः, अवर्णात् उपसर्गात् परतः सुबन्तप्रकृतिकः धातुः यः ऋकारादिः भवति तयोः उभयोः स्थाने वृद्धिरेकादेशः भवति इत्येव व्याख्यानं कर्तव्यम् इति भाष्ये उक्तम् अस्ति। अहं पुनरपि आसां द्वित्राणां पङ्क्तीनाम् आशयमुखेन भवतां कृते कथयामि किं कथयितुम् इच्छति। नाम भाष्ये अस्य सूत्रस्य उदाहरणत्वेन कीदृशानि उदाहरणानि स्वीकर्तव्यानि इति चेत् यानि उपार्कारयति इति वत् श्रूयमाणानि वर्तन्ते। ऋकारयति, ऋकारम् आत्मानम् इच्छतीति, ऋकारम् आत्मनः इच्छतीति ऋकारयति, एतादृशानि रूपाणि तत्र स्वीकृतव्यानि। यदा पुत्रम् आत्मनः इच्छति पुत्रीयति इत्यादिवत् अत्रापि एतादृशानि एव उदाहरणानि स्वीकर्तव्यानि। अन्यानि कृदन्तेन क्विपा, ततः, सनाद्यन्तेन क्विपा अथवा सनादिक्विपा धातोः तत्र नामधातोः अथवा सुबन्तधातोः निर्माणं यद्यपि शक्यते, ऋच्छ इत्यस्य नामधातुत्वं यद्यपि शक्यते, परन्तु तन्न तादृशानि उदाहरणानि अत्र स्वीकर्तुं न शक्यते। अत्र उपार्कारयति इत्येतत् सदृशानि इत्येतत् तुल्यानि उदाहरणानि एव अत्र स्वीकर्तुं शक्यन्ते इति कश्चन सिद्धान्तः अत्र उक्तः। अस्तु, अग्रे गच्छामः। ननु वाग्रहणादेव सिद्धे आपिशलिग्रहणं व्यर्थम् इत्यतः आह। इदानीम् अग्रिमं विचारं कथयति। सूत्रार्थः मन्ये अस्माभिः बुद्धौ स्थापितः वर्तते। अचिरेण अस्य सूत्रार्थस्य उदाहरणे तत्र स्पष्टीकरणं करिष्यते। तर्हि तत्र उच्यते वाग्रहणादेव सिद्धे आपिशलिग्रहणं व्यर्थम् इत्युच्यते। नाम कुतः आपिशलिग्रहणं कर्तव्यं? यतः वा इत्यनेनैव खलु सिद्धं भवति। आपिशलि इति वर्तते। अपिशलि इति मया उक्तमासीत् खलु? न, अपिशलेः प्रायः अपत्यम् आपिशलिः अथवा अपिशलि अथवा साक्षात् आपिशलिः इत्येव नाम स्यात् कदाचित्, अथवा अपिशल इति स्यात्। अपिशल इत्यस्य अपत्यं गोत्रापत्यं वा आपिशलिः इति भवितुम् अर्हति। अस्तु, सः कश्चन ऋषिः। एवं खलु? नाम सूत्रमेतावदेव भवतु इत्युच्यते। कियत्? वासुपि। आपिशलिग्रहणं कुतः? एवं खलु? यतः लोपशाकल्यस्य तेन पदान्ते विद्यमानयोः यवयोः अवर्णपूर्वयोः अशिपरे विकल्पेन लोपः क्रियते इति वयं जानीमः, वा न वा?
वकारस्य लोपः विकल्पेन भवति तेन। परन्तु सः विकल्पः तत्र कुतः सिद्धः ज्ञायते वा? पठितम् अस्माभिः, विस्तरेण पठितं व्याख्यायामपि। शाकल्यनामग्रहणपूर्वकम् एवं खलु? नाम शाकल्यस्य मते लोपो भवति, अन्येषां मते न भवति इति तत्र विकल्पः अस्माभिः साधितः। परन्तु अत्र तु आपिशलिग्रहणम् अपि वर्तते, वाग्रहणमपि वर्तते। अथवा वाग्रहणं न कर्तव्यम् अथवा आपिशलिग्रहणं न कर्तव्यम्। वाग्रहणे सत्येव वा सुपि अपेक्षितः अर्थः लभ्यते, अर्थात् विकल्पार्थः लभ्यते, विकल्पः लभ्यते। अथवा वाग्रहणं न कर्तव्यं, सुप्यापिशलेः इति वक्तव्यम्। आपिशल्याचार्यस्य मते वृद्धिरेकादेशः भवति, अन्येषां मते न भवति। अतः विकल्पसाधनाय सूत्रकारेण पाणिनिना तत्र उभयोः मध्ये कस्यचित् एकस्य एव ग्रहणं कर्तव्यम्, अन्यतरस्य एव ग्रहणं कर्तव्यं, वा अथवा आपिशलेः। तथापि तत्र व्याख्यात्रापक्षः एवम् उक्त्वा उत्थाप्यमानः वर्तते यत् प्रकृते आपिशलिग्रहणं मास्तु, वाग्रहणम् एव भवतु इति। तर्हि एतादृशजिज्ञासायां जातायां कथयति मूले, तद् मूले यदुक्तं तद् इङ्गितीकरोति व्याख्याता। आपिशलिग्रहणमिति मूले पश्यन्तु, आपिशलिग्रहणं पूजार्थम् इति। सत्यं जानाति, पाणिनिः जानाति, भोः विकल्पः एव साधनीयः। ज्ञात्वापि सः आपिशल्याचार्यस्य ग्रहणम् अत्र कुर्वन्नस्ति इति कृत्वा किं तद् इति चेत् पूजार्थं, नाम सम्माननार्थम् इति। प्राक्तनाः आचार्याः पूजास्थानीयाः सन्ति मम इति अतीव गौरवस्य भावम् अन्तः स्थापयन् तान् प्रति महर्षिः पाणिनिः स्वपूर्वजान् सूत्रेषु स्मरति। वस्तुतः एतादृशस्थलेन अस्माभिः कश्चन सन्देशः अपि प्राप्तव्यः, ऋषेः दृष्टिः काचित् प्राप्तव्या। पश्यन्तु, दशाधिकानाम् आचार्याणां स्मरणं ऋषिणा स्वकीये अष्टाध्यायीग्रन्थे कृतं वर्तते स्मरणं। तत्र कथं सः अतीव सत्कारेण आदरपूर्वकं स्वकीयान् अग्रजान् अथवा पूर्वस्थान् ऋषीन् स्मरति। यः कोऽपि तत्र अहङ्कारस्य भावः अथवा मात्सर्यस्य लेशोऽपि अस्माकं सभ्यतायां न भवतु इत्येव सन्देशः अस्माकं ऋषिभिः अस्माकं कृते प्रदीयते। न तेषु तु तादृशाः गुणाः अस्माभिः, तादृशाः दुर्गुणाः चिन्तयितुमपि न शक्यन्ते। कुतः? अत एव ते ऋषयः शिष्टाश्च। एतादृशेभ्यः गुणेभ्यः दुर्गुणेभ्यः ये सर्वदा दूरे, अथवा ते दुर्गुणाः तेषु कदापि चिन्तयितुमपि न शक्यन्ते। अस्तु, सत्यं तर्हि वाग्रहणेन एव तत्र विकल्पः सिद्धः। तथापि आचार्यस्य स्मरणं यदत्र व्यधायि, तत्स्मरणेन अत्र ज्ञातव्यं यत् अत्र आपिशलिग्रहणम् आचार्येण पूजार्थं, तस्य सम्माननार्थं कृतं वर्तते। कुतः? यतः तेनापि एतादृशी व्यवस्था उक्ता वर्तते इति कृत्वा। समीचीनम्। अस्तु, इदानीम् अस्माभिः उदाहरणं साधनीयं वर्तते। पूर्वं नामधातुविषये यदुक्तं गतपङ्क्तिषु द्वित्रासु, तद्विषये यदि कश्चन संशयः भवताम् अवशिष्टः स्यात्, तर्हि तस्य निवारणं कदाचित् उदाहरणस्य श्रवणेन अथवा उदाहरणस्य ज्ञानानन्तरं भवतां स्यात् इति अहं भावयामि। मूले पश्यन्तु, उदाहरणमस्ति प्रार्षभीयति इति। प्रार्षभीयति इति उदाहरणस्य सिद्धिः कथं, तद् क्रमशः गच्छन्नस्ति व्याख्याता अस्माकं कृते, सरलतया बोधयन्नस्ति। अतः तत् पश्यामः।
वृषभम् आत्मनः इच्छति इत्यर्थे सुबात्मनः क्यच् सनाद्यन्ता धातवः इति धातुत्वम्। एवं खलु? यद्यपि नामधातुप्रकरणे एतं विषयं वयं विस्तरेण पठिष्यामः, एवं किल? तथापि अत्र आरब्धप्रसङ्गानुरोधेन अथवा आरब्धः यः प्रसङ्गः वर्तते तदनुसारेण अस्माभिः अत्रैव स्पष्टता विधेया। एवं खलु? ऋषभम् आत्मनः इच्छति। ऋषभशब्दस्य अर्थः कोशं दृष्ट्वा ज्ञातुं शक्यते, स्वरविशेषस्यापि नाम वर्तते इति विग्रहः। तत्र अस्मिन् अर्थे ऋषभशब्दात् क्यच् प्रत्ययः भवति। क्यचः य अवशिष्यते। विशिष्य अत्र विद्यमानप्रक्रिया तु नामधातुप्रकरणे अस्माभिः सूक्ष्मतया चिन्तयिष्यते। सद्यः अत्र अत्रत्य अपेक्षानुसारं चिन्तनं करिष्यते। तर्हि सुपात्मनः क्यच् इत्यनेन क्यच्, क्यचः कः अवशिष्यते? य इत्यवशिष्यते। का स्थितिः जाता? ऋषभ य, एवं किल? सनाद्यन्ता धातवः इत्यनेन धातुत्वं। ऋषभ य इत्यस्य धातुसंज्ञा सम्पन्ना। यतः क्यच् यः वर्तते सः सनादिषु अन्तर्भवति। सनादिषु अन्तर्भवति इति कृत्वा सनाद्यन्ताः ये सन्ति तेषां धातुसंज्ञा सनाद्यन्ता धातवः इत्यनेन उच्यते। ततः सुपो धातुप्रातिपदिकयोः इत्यनेन सुपो लुक्, अर्थात् तदेव ऋषभ अम् इति द्वितीयान्तात् वस्तुतः भवति एषः कः? क्यच् प्रत्ययः। एवं खलु? ऋषभ अम् क्यच्, अतः अम् इति सुपः लुक् भवति। ऋषभ य, क्यचः य अवशिष्यते इति उक्तमेव। तदनन्तरं सूत्रमितोपि अग्रे पठिष्यते अस्माभिः। क्यचिच, क्यचिच इत्यनेन ईत्वं भवति। नाम क्यचि परतः ततः पूर्वं यः अस्ति अकारः तस्य स्थाने अत्र ईकारादेशो भवति। ऋषभ इत्यत्र भकारोत्तरवर्ती यः अकारः तस्य स्थाने ई इति भवति। अतः ऋषभीय एतावान् धातुः अस्माकं सविधे सम्पद्यते। समीचीनं। तर्हि पश्यन्तु, दृष्टं खलु कथं शब्दरूपम् अथवा सुब्रूपम् अथवा सुबन्तं, ऋषभम् इति सुबन्तं खलु अत्र, कथं सुबन्तं तत्र धातुत्वं प्राप्नोति इति काचित् विशिष्टा व्यवस्था अस्माकं संस्कृतभाषायां वर्तते। एवं किल? अतः तत्र ऋषभीय इति धातुः नामधातुः सम्पन्नः अथवा सुब् धातुः सम्पन्नः। समीचीनम्। अग्रे उच्यते ऋषभीय इति धातोः इदानीम् अग्रे कथयति लट्। नाम लट् इति प्रत्ययः भवति अथवा लकारः भवति, तस्य स्थाने तिप् प्रत्ययः। ऋषभीय ति मध्ये शप् आगच्छति। ऋषभीय अति पररूपं, पूर्वपरयोः स्थाने पररूपं भवति। नाम द्वयोः अकारयोः स्थाने ऋषभीय अति ऋषभीयति। समीचीनं। प्र उपसर्गं योजयामः। प्र ऋषभीयति इति स्थिते इति कथयति अग्रे। समीचीनम्। अनेन वृद्धिः आकारः रपरत्वम्। अनेन केन? वासुप्यापिशलेः इत्यनेन। मूले पश्यन्तु, इदानीं प्र ऋषभीयति इत्यवस्थायाम् इदानीं सूत्रार्थं स्वीकृत्य पुनः तस्य सूत्रार्थस्य अत्र सङ्गतिं कुर्वन्तु। एवं खलु? किमुक्तं तत्र मूले? सूत्रार्थं पश्यन्तु, अवर्णान्ताद् उपसर्गात्। अवर्णान्तः उपसर्गः कः? प्र। कुतः? तस्य अन्ते अ अस्ति। अग्रे कथयति ऋकारादौ सुब्धातौ परे ऋषभीयति इति सुबन्तः धातुः, नाम नामधातुः अस्माभिः निर्मितः यः, सः ऋकारादिः अस्ति वा न वा? इत्येतत् सत्यम् अस्ति। वृद्धिरेकादेशः वा स्यात्, नाम वृद्धिरेकादेशः विकल्पेन भवति इति। गुणः प्राप्तः आसीत् केन? आदुगुणः इत्यनेन, परन्तु तं गुणं प्रबाध्य वृद्धिरेव भवति इत्यर्थः। अतः प्रार्षभीयति इति प्रयोगः तत्र
सिद्धः भवति। अ ऋ अनयोः स्थाने आर् इति भवति। प्रार्षभीयति इति प्रयोगः सिद्धः भवति। समीचीनम्। अग्रे कथयति प्रार्षभीयति। तत्र मम टीकायां व्याख्यायां रपरत्वम् एतदनन्तरं प्रार्षभीयति इत्येव लिखितम् अस्ति। तत् सम्यक् कर्तव्यं। यथा प्रार्षविहीयति इति तु साधितम्। अधुना वृद्ध्यभावे गुणे सति प्रयोगः यः अपेक्षितः, यस्मिन् पक्षे वृद्धिः न भवति, तादृशः प्रयोगः अपेक्षितः प्रर्षभीयति इति। अतः तत्र कथयति, किं कथयति पश्यन्तु। वृद्ध्यभावपक्षे आदुगुणः इति रपरत्वं, नाम यत्र वृद्धिः न भवति तत्र आदुगुणः इत्यनेन रपरत्वं भवति। यथा कृष्णऋद्धिः कृष्णर्धिः, एवमेव प्रऋषभीयति प्रर्षभीयति इति प्रयोगो भवति इत्यर्थः। समीचीनम्। एवञ्च उदाहरणानि दर्शितानि, उदाहरणद्वयं दर्शितम्। अग्रे कथयति सावर्ण्यादिति। मूले पश्यन्तु किमुक्तम्। सावर्ण्याद् लुकारस्य ग्रहणं क्व तत्र उपसर्गाद्धृतिधातौ इत्यस्मात् ऋति खलु अनुवर्तते। अतः ऋकारेण लुकारस्यापि ग्रहणम् अत्र भवति इत्यर्थः। कुतः? तत्र ऋलुवर्णयोः मितः सावर्ण्यं वाच्यम् इति वार्तिकेन तदेव कथयन्नस्ति अग्रे। ऋलुवर्णयोः इति सावर्ण्यात् ऋति इत्यनेन लुतोऽपि ग्रहणमित्यर्थः। नाम लुवर्णः अपि अत्र गृहीतो भवति इत्यर्थः। समीचीनम्। अतः प्रयोगद्वयम् इतोपि लप्स्यते। किम्? उपाल्कारयति उपल्कारयतीति इति। तर्हि उपाल्कारयति इति प्रयोगः साधनीयः वर्तते। कथं तस्य विग्रहः? तत् कथयति। लुकारम् आत्मन इच्छति इत्यर्थे क्यजादिपूर्ववत्, एवं किल? लुवर्णः यः वर्तते तं लुवर्णम् इच्छति इत्यर्थः। तर्हि लुकार इत्यस्मात् लुकारम् इत्यस्मात् सुबन्तात् लुकार सुप आत्मनः क्यच् इत्यनेन क्यच् प्रत्ययः सनादिः सः। का स्थितिः? तत्र लुकार य इत्यवस्थायां पूर्ववत् तत्र स्वधातुप्रातिपदिकेन लुक् कृतः, क्यचि च इत्यनेन इत्वं लुकारीय। लुकारीय इत्यस्य सनाद्यन्ताधातवः इत्यनेन सूत्रेण धातुसंज्ञा, ततः लटिति पिशपि लुकारीयति इति क्रियापदं भवति सिद्धम्। तत्र उप इति उपसर्गं योजयामः। अतः उप लुकारयति इत्यवस्थायां तत्र उपसर्ग एतद् वासुप्यापिशलेः इत्यनेन सूत्रेण तत्र वृद्धिरेकादेशो भवति। अतः अ लु अनयोः उभयोः स्थाने आ इति वृद्धिवर्णः लपरः सन् भवति। उरन् रपरः इत्यत्र रप्रत्याहाराश्रयणात् लपरः सती एव एषा वृद्धिः भवति, अथवा लपरः सन्नेव अयम् आ इति वर्णः भवति। अतः आल् इति एकादेशः भवति। अकारस्य उप इत्यस्य अकारस्य लुकारीयति इत्यस्य लु वर्णस्य स्थाने च आल् इति एकादेशः भवति। अतः उपाल्कारीयति इति प्रयोगः सिद्धः भवति। अग्रे कथयति। वृद्ध्यभावपक्षे गुणः लपरत्वं, नाम यस्मिन् पक्षे वृद्धिः न भवति तस्मिन् पक्षे गुणस्तु भवत्येव। अतः तत्र अ इति गुणवर्णः लपरः सन् प्रवर्तते, अल् इति गुणः भवति। अतः पक्षे उपल्कारीयति इति रूपम् अपि लभ्यते इत्यर्थः। अतः इमानि रूपाणि तत्र ऋति इत्यत्र ऋलुवर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकस्य प्रवृत्त्या
लुकारे परतः अथवा लुकारादौ नामधातु लुकारादौ सुब्धातौ परतः अपि इदं वैकल्पिकं वृद्धिविधानं प्रवर्तते इत्यर्थः। एवं किल। अग्रे कथयति तपरत्वादिति। मूले पश्यन्तु, मूले किम् उक्तवान्? तपरत्वात् दीर्घेन। भोः, तपरकरणं कृतं क्व ऋति इत्यत्र उपसर्गादृतिधातौ इत्यस्मात् खलु अष्टाध्याय्यां तु साक्षात् पृष्ठे एव सूत्रमिदं वर्तते, अथवा इतः अग्रे साक्षात् अव्यवहितं वासुप्यापिशलेः इति सूत्रं वर्तते। अतः गतसूत्रात् ऋति इति यत्पदमायाति तत्र तपरकरणं वर्तते भोः। अतः तपरत्वात् दीर्घेन तदेव कथयति, पश्यन्तु व्याख्यातारं। ऋतीति तपरकरणेन तत्कालस्यैव ग्रहणात्। तपरस्य वयं प्रयोजनं जानीमः। तपरस्तत्कालस्य तत्कालस्य एव ग्रहणात् दीर्घऋकारे परे, नाम दीर्घः ऋकारः यदा परतः भवति तदा वृद्धिविकल्पोऽयं न भवति। न, अयं वृद्धिविकल्पः न भवति, किन्तु गुण एव इत्यर्थः। अतः ऋकारम् आत्मनः इच्छति इति विग्रहे सति उप इति उपसर्गश्च पूर्वं यदि वर्तते तर्हि उपर्कारयति इत्येव प्रयोगः, न तु उपार्कारयति इति प्रयोगो भवति इति तत्र अवगन्तव्यम्। एवं खलु, तेन गुणः एव भवति इति उच्यते। अतः किं कथयति अग्रे, किम् उदाहरणे किं कथयति? ऋकारीयति इति। ऋकारम् आत्मनः इच्छति इत्यर्थे क्यजादिपूर्ववत्, क्यजादयः पूर्ववत् प्रवर्तन्ते इत्यर्थः। यदि तु ह्रस्वः ऋवर्णः स्यात् ऋकारयति इति, तर्हि तु वृद्धिः भवितुमर्हति विकल्पेन। उपार्कारयति, यथा भाष्यस्य उदाहरणम् उपरि श्रुतं खलु अस्माभिः, उपार्कारयति, अथवा पक्षे गुणोऽपि उपर्कारयति इति। परन्तु दीर्घ ऋकारादिः धातुः यदि परतः वर्तते अवर्णान्ताद् उपसर्गात्, तर्हि तु वृद्धिः न, केवलः गुण एव। तत्र तु उपर्कारयति इत्येव प्रयोगः इत्यर्थः। अग्रे कथयति ऋकारम् आत्मनः इच्छति इत्यर्थे क्यजादिपूर्ववत्, तद् वयं जानीमः। उदाहरणद्वये यथा पठितं तद्वदत्रापि इत्यर्थः। वृद्ध्यभावादत्र गुणे एव, नाम वृद्धिः न भवति इति कृत्वा केवलः गुण एव भवति, नान्यत् किमपि इत्यर्थः। अतः उपार्कारयति इत्येव समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः वर्तते, यः अस्माभिः बुद्धौ स्थापनीयः। एवञ्च मित्राणि, अस्माभिः एतावता महता श्रमेण अथवा दीर्घया यात्रया तत्र दीर्घसन्धेः निरूपणं कृतं। तत्र सर्वादौ वृद्धिरेचि, तदनन्तरम् एते धत्यूट्सु, तदनन्तरं तत्र अक्षादौ हीन्यामुपसङ्ख्यानम् इति वार्तिकं, स्वादिरेरीणोः इति वार्तिकं, प्रादौ होढोढ्येषेषु इति, ततः तत्र प्रवत्सदर्गम्बलवसनदशार्णानाम्णे इति, तदुत्तरम् उपसर्गादृधातौ, तदनन्तरम् एतद् वासुप्यापिशलेः मध्ये अन्तादेवच्च खरवसानयोर्विसर्जनीयः इति सूत्रद्वयमपि आनुषङ्गिकतया पठितम् इति भवतु। एवञ्च एतावान् वृद्धिप्रपञ्चः अस्माभिः बुद्धौ स्थापनीयः। पाणिन्यष्टके तावत् वृद्धिप्रकरणे अन्यानि सूत्राणि कदाचित् स्युः, यानि अत्र न पठितानि, यथा आटश्च इत्यादीनि, अथवा कानिचन छन्दसि एव नियमनं कुर्वन्ति तादृशानि अपि स्युः। तानि तु अग्रे अग्रे यथा प्रकरणं, नाम उचिते समुचिते प्रकरणे अग्रे
तत्तत्प्रकरणे पठिष्यन्ते ग्रन्थकारेण। सद्यः तावत् सिद्धान्तकौमुदीग्रन्थानुसारम् इहैव वृद्धिप्रपञ्चः समाप्तिं याति। अधुना वयं तत्र सूत्रान्तरं पठिष्यामः। अच्सन्धौ अवान्तरसन्धेः भेदान्तरञ्च पठिष्यामः इत्यपि बुद्धिं कृत्वा अग्रिमसूत्रे वयं तत्र प्रवृत्ताः भवामः। सूत्रं वर्तते तत्रैव षष्ठाध्यायस्य प्रथमे पादे चतुर्नवतं सूत्रं वर्तते अथवा चतुर्नवतितमं सूत्रं वर्तते। एङ्गिपररूपम् इति। तत्र एङि एङ् इति शब्दस्य सप्तमी विभक्तेः एङि इति रूपं भवति। पररूपम् इति प्रथमान्तं विधीयमानं वर्तते। व्याख्याता किं कथयति तत् पश्यन्तु। उपसर्गात् इति धातौ इति चानुवर्तते। नाम उपसर्गात् दृधातौ इत्यस्मात् सूत्रात् उपसर्गात् ऋति धातौ उपसर्गात् धातौ इति पदद्वयम् अत्र अनुवृत्त्या लभ्यते। अग्रे कथयति आदिति अनुवृत्तम् उपसर्गाद् इत्यस्य विशेषणम् इति तदन्तविधिः। कुतः आत् इत्यनुवर्तते इति चेत् आद्गुणः इत्यस्मात् आत् इत्यनुवर्तते। तर्हि तद् आत् इति अनुवृत्तम् उपसर्गादृधातु इत्यस्मात् उपसर्गादिति लभ्यते तस्य विशेषणं यथा गतेषु सूत्रेषु दृष्टं तद्वदेव नाम अवर्णान्तात् उपसर्गात् एतादृशः अर्थः लप्स्यते इत्यर्थः। किं कथयति उपसर्गादित्यस्य विशेषणं तदन्तविधिः इति कृत्वा तदन्तविधिः नाम इति तदन्तविधिः अर्थात् इत्यतः तदन्तविधिः इत्यर्थः। ततः अग्रे कथयति यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषया तदादिग्रहणं तत्तु पूर्वमपि आसीत् सर्वत्र। यथा उपसर्गादृधातौ नाम ऋकारादौ धातौ इत्यत्र यथा अर्थः लब्धः एवमेव ऋकारादौ सुब्धातौ परतः इति वासुप्यापिशले इत्यत्र यः अर्थः लब्धः तद्वद् अत्रापि यस्मिन् विधिस्तदादावल्ग्रहणे इति परिभाषया इति न्यायेन तदन्तविधेः बाधौ भवति तत्र तदादिग्रहणं भवति। अतः एङादौ धातौ परे इति अर्थः अस्माभिः लप्स्यते सूत्रार्थकरणसमये। अग्रे कथयति एकः पूर्वपरयोः इति चाधिकृतं नाम एकः पूर्वपरयोः इत्यनयोः अत्र नाम इति पदस्य इति सूत्रस्य अत्र अधिकारो वर्तते। तदाह अतः कथयति अवर्णान्तादित्यादिना इति नाम सूत्रार्थं पश्यन्तु इति। अवर्णान्तादुपसर्गाद् एङादौ धातौ परे। इदानीं यः धातुः परतः अपेक्षितः तस्य निमित्तं किञ्चन परिवर्तितं। पूर्वमस्माभिः दृष्टं तत्र ऋकारादौ धातौ परतः इति। इदानीम् एङादिः धातुः यः भवति सः परतः अपेक्षितः भवति इति। अतः एङादौ धातौ परे पररूपमेकादेशः स्यात् इति। एकादेशः कथयति अधः व्याख्याने पूर्वपरयो इति शेषः नाम एकादेशः यः भवति सः कयोः स्थाने भवति इति चेत् पूर्वपरयोः एव खलु स्थाने भवति। कश्चन पूर्ववर्णः अपेक्षितः कश्चन च परवर्णः अपेक्षितः अतः पूर्वपरयोः स्थाने अयम् एकादेशो भवति इत्यर्थः। एवं किल। अस्तु तर्हि सूत्रार्थः ज्ञातः। सूत्रार्थो ज्ञातश्चेत् तर्हि इदानीम् उदाहरणे प्रवृत्तिं कुर्मः। प्रथमतया उदाहरणं प्रदीयते प्रेजते इति। तत्र
प्र इति उपसर्गः स्वीकरिष्यते, एजते इति च क्रियापदं स्वीकरिष्यते। सोऽयम् एजते इति क्रियापदं कस्मात् धातोः सिद्ध्यति इति एतं विषयं स्पष्टीकुर्वन् तत्र कथयति किम्? एज्ऋदीप्तौ, एवं खलु, एज्ऋदीप्तौ इति यः धातुः सः आत्मनेपदी धातुः भवति। अतः प्र एजते इति स्थिते वृद्धिरेचि इति वृद्धिं बाधित्वा, वृद्धिः खलु प्राप्ता भवति कस्यां स्थितौ? प्र एजते इत्यस्यां स्थितौ। यथा कृष्ण एकत्वम् इत्यादौ तथा। परन्तु वृद्धिः अनभीष्टा अत्र, अन्यथा प्रईजते इति रूपं स्यादित्यर्थः। रूपप्रयोगस्तु प्रयोजते इत्येव अपेक्षितः। अतः उच्यते प्र एजते इति स्थिते वृद्धिरेचिति वृद्धिं बाधित्वा अनेन पररूपम् एकारः, नाम अनेन सूत्रेण, केन? अस्माकं एङि पररूपम् इत्यनेन पररूपं भवति। पूर्वं कः? पूर्ववर्णः कः? अकारः। प्र इत्यस्मिन् उपसर्गे यः अन्त्यः सः। परवर्णः कः? एकारः। अतः अनयोः उभयोः अपि स्थाने पररूपम् इत्याख्यः एकादेशः भवति। अतः प्रेजते इति सिद्धं भवति। अग्रे कथयति एजृकम्पने इति तु परस्मैपदी, नाम अयं धातुः तु परस्मैपदी धातुः वर्तते, आत्मनेपदी न भवति। तत्र रूपान्तरञ्च भवति। अस्तु, इति एकमुदाहरणं। द्वितीयम् उदाहरणं भवति उपोषति इति। तत्र उप उपसर्गः स्वीकरिष्यते, ओषति इति च क्रियापदं स्वीकरिष्यते। परन्तु उप ओषति इत्यत्र तत्र ओषति इति क्रियापदं कस्मात् धातोः लब्धं तदुच्यते। कथयति उषदाहे लट् तिप् शप् लघुपदगुणः, एवं खलु। उष लट्, उष तिप्, मध्ये शप् आगच्छति, उष अ ति, तदनन्तरं पुगन्तलघुपदस्य चैत्यनेन उष इत्यत्र यः उ इति वर्णः वर्तते तस्य स्थाने ओ इति गुणः भवति। अतः ओषति इति सिद्ध्यति। कथयति उप ओषति इति स्थिते वृद्धिं बाधित्वा अनेन ओकारः, नाम अनेन सूत्रेण तत्र पररूपत्वेन ओकार एव लभ्यते इत्यर्थः। एवं किल। अतः पूर्वम् अत्र वर्तते अ, परतः ओषति इत्यस्य च वर्तते ओकारः। अतः अनयोः द्वयोः अपि स्थाने ओ इत्येव भवति। उपोषति इति रूपं सिद्धं भवति। समीचीनम्। इति उदाहरणद्वयम् अत्र सिद्धम्। समीचीनम्। इदानीम् अत्र कश्चन सैद्धान्तिकः विचारः वर्तते। सः सैद्धान्तिकः विचारः अपि श्रोतव्यः। किमुच्यते? परन्तु तस्य सैद्धान्तिकस्य विचारस्य अवतरणिका या उच्यमाना वर्तते सा अवतरणिका श्रोतव्या। किमुच्यते तत् श्रूयताम्। ननु एडको मेषः, एडकः नाम कः? मेषः, नाम मेषस्य नामान्तरं भवति एडकः इति। तम् आत्मनः इच्छति। किं, कः प्रयोगः भवति? एडकीयति। यथा पूर्वम् अस्माभिः ऋकारयति, लुकारीयति इत्यादीनि उदाहरणानि साधितानि, तद्वदत्रापि उपेडकीयति, तत्र एडकीयति इति रूपं सिद्धं भवति। कथयति उप एडकीयति इति स्थिते अनेन नित्यमेव पररूपं स्यात्। केन? एङि पररूपं। यथा एडकीयति इति तादृशः धातुः, तादृशः
तादृशः धातुः अथवा तादृशं क्रियापदं परतः वर्तते यः एङादिः वर्तते। अतः नित्यमेव पररूपं स्यात्। नित्यमेव पररूपं स्यात् यदि, तर्हि उपेडकीयति इत्येव प्रयोगः स्यात्। कथयति अग्रे, इष्यते तु वृद्धिरपि, परन्तु वृद्धिरपि अपेक्षिता, नाम पक्षे वृद्धियुक्तं रूपमपि अपेक्षितम्। उपैडकीयति इत्यपि प्रयोगः अपेक्षितः, उपेडकीयतीति पररूपयुक्तं रूपमपि अपेक्षितम्। एवं खलु? तर्हि यत् पररूपम् अत्र एङि पररूपम् इत्यनेन आर्धं वर्तते, तत्र कथं पक्षे वृद्धिरपि लभ्येत, तदर्थं काचिद् युक्तिः अत्र अस्ति उच्यमाना। सा च युक्तिः अस्माभिः अवधानेन श्रोतव्या। यद्यपि अत्र आदौ पूर्वपक्षः अवगन्तव्यः, सः पूर्वपक्षः तावान् क्लेशः तस्य अवगमने नास्ति इति अहं चिन्तयामि। तदनन्तरम् इतः अग्रे समाधानं तस्य स्पष्टं भविष्यति। नाम अत्र अस्माभिः वृद्धिरपि प्रतिपादनीया वर्तते। अतः तत्राह किमाह इहेति, तत्र मूले पश्यन्तु, इह वा सुपि इत्यनुवर्त्य, खलु तत्र वाक्यभेदेन व्याख्येयम् इत्युच्यते। नाम गतसूत्रं तद् यद् सूत्रम् अस्माभिः पठितं खलु, वासुप्यापिशलेः इति, ततः वासुपि इति आनयम्, अत्र तस्य अनुवृत्तिः कर्तव्या। एवं खलु? एङि पररूपम् इत्यत्र नाम इति सूत्रं प्रति वासुपि इति अनुवर्तते। नाम वासुप्यापिशलेः इत्यस्मात् वासुपि इत्यस्य अनुवर्तनं स्वीकर्तव्यम्। एवं खलु? तत्र उच्यते, मूले किमुक्तं, वाक्यभेदेन व्याख्येयं। नाम एकम् अन्यत् सूत्रार्थं वयमत्र करिष्यामः। यः सूत्रार्थः एतावता अस्माभिः पठितः, सः सूत्रार्थस्तु अस्त्येव। अवर्णात् उपसर्गात् एङादौ धातौ परे पररूपमेकादेशः स्यात् इति तु सूत्रार्थः अस्त्येव, तत्र तु क्लेशः नास्ति। स च तथैव स्थास्यति। तत्सूत्रार्थानुसारञ्च नित्यमेव पररूपं भविष्यति। प्रेजते उपोषति इत्यत्र, तत्र वृद्धेः अवकाशः एव नास्ति। परन्तु एतत् सूत्रं प्रति वासुपि इत्यनयोः पदयोः अनुवर्तनं विधाय तत्र वाक्यभेदेन अस्य सूत्रस्य व्याख्या कर्तव्या। नाम भिन्नम् एकं वाक्यं, भिन्नः एकः सूत्रार्थः रचनीयः। सः सूत्रः स एव सूत्रार्थः भविष्यति इति न। पूर्वं यः सूत्रार्थः अस्माभिः कृतः वासुपि इत्यस्य अनुवर्तनं विना यः सूत्रार्थः अत्र मूले कृतः सोऽपि भविष्यति, सः अस्त्येव। परन्तु वासुपि इत्यनयोः पदयोः अनुवर्तनानन्तरं यः सूत्रार्थः अस्माकं सविधे अत्र लब्धः भविष्यति, सोऽपि सूत्रार्थः अपेक्षितः। कुतः? उपैडकीयति इत्यत्र वृद्धिः साधनीया वर्तते इति एतदर्थम्। अतः अग्रे कथयति, तच्च नैकवाक्यतया सम्बध्यते। तच्च न एकवाक्यतया सम्बध्यते। नाम एकवाक्यतया न सम्बध्यते। नाम एकमेव वाक्यं न कर्तुं शक्यते। एकमेव वाक्यं नाम कः अभिप्रायः चेत्, वासुपि इति सूत्रार्थम् इति अनुवर्तनं विधाय तत्र नाम तादृश एङादौ धातौ परतः यः एङादिः धातुः तत्र सुब् धातुः भवति, तादृश एङादौ सुबन्ते च धातौ परतः, सुब् धातौ परतः, कस्मात् परतः? अवर्णान्तादुपसर्गात् परतः पूर्वपरयोः स्थाने वृद्धिरेकादेशः विकल्पेन स्यात् अथवा पररूपं विकल्पेन स्यात् इति एकेनैव वाक्येन वयं समग्रं सूत्रार्थं कर्तुं न शक्नुमः, अनिष्टता भविष्यति। परन्तु वाक्यभेदेन एव अत्र व्याख्येयम्। किमर्थं वाक्यभेदेन व्याख्येयं तद्विषये वयम् अग्रिमे पाठे रहस्यम् उद्घाटयिष्यामः। सद्यः तावत् अद्यतनपाठे
एतावदेव वयं पठिष्यामः। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अत्सन्धिप्रकरणस्यास्य तत्र द्विचत्वारिंशः पाठः अपि समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।